हरि ओं संस्कृतछात्राः अष्टमकक्षा संस्कृतछात्रेभ्यः सर्वेभ्यः संवेदमालिकायाः संस्कृतपाठार्थं सर्वेषां पुनरेकवारं स्वागतं करोमि। वयं सर्वे जानीमः गुरुदर्शनेन गुरु आशीर्वादेन गुरुवन्दनेन अस्माकं कार्याणि सफलानि भवन्ति इति वयं जानीमः। अतः अद्यतनपाठं गुरुवन्दनया प्रारम्भं कुर्मः। मया सह भवन्तः सर्वे अपि गायन्तु। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। भवन्तः सर्वे जानन्ति संस्कृतं नाम दैवी वाक् दैवी वाणी। भारतस्य प्रतिष्ठे द्वे संस्कृतं तथा संस्कृतिः। संस्कृते संस्कृतिः निहिता अस्ति। अतीव सनातनी भाषा अस्ति संस्कृतभाषा। अद्यापि जीवन्ती भाषा अस्ति। राष्ट्रीयैकताकारिणी भाषा अस्ति। विश्वभाषा भवितुम् अपि अर्हा अस्ति। मधुरा भाषा, हृद्या, रमणीया अस्माकं भाषा। वयं सर्वे जानीमः संस्कृतभाषायां न केवलं मन्त्राः श्लोकाः अपि तु संस्कृतभाषायां विज्ञानविषयः, गणितविषयः, आयुर्वेदविषयः, योगविषयः, विमानशास्त्रविषयः इत्यादयः विषयाः अपि सन्ति इति जानीमः। तर्हि अद्यतनपाठस्य प्रारम्भं कुर्मः। भारते बहवः ज्येष्ठाः अजायन्, तथैव महापुरुषाः स्वामिनः अपि आसन्, इदानीमपि सन्ति। मठानां कारणेन संस्कृतिः तथा संस्कृतम् अद्यापि रक्षिता अस्ति। तेषु श्री श्री आदिशङ्कराचार्याः भारते सर्वत्र मठान् स्थापयित्वा श्रेष्ठाः अभवन्। ते धार्मिकक्षेत्रे श्रेष्ठाः अभवन्। श्री श्री पेजावरमठस्वामिनः अपि धार्मिकक्षेत्रे, स्वामी विवेकानन्दः आध्यात्मिकक्षेत्रे, चरकसुश्रुतादयः आयुर्वेदशास्त्रे, तथैव महाराजः छत्रपति शिवाजी महाराजः राजनीतिक्षेत्रे, तथैव डॉक्टर अब्दुल कलाम वैज्ञानिकक्षेत्रे, सर् एम् विश्वेश्वरय्य महोदयः तन्त्रज्ञानक्षेत्रे, तथैव तुलसी रामदासः रामायणं रचयित्वा श्रेष्ठः सर्वे अपि श्रेष्ठाः अभवन्। स्वस्वक्षेत्रेषु श्रेष्ठाः अभवन्, पण्डिताः अभवन्, महन्तः अभवन्। अत्र जाताः बहवः अनेकेषु क्षेत्रेषु परिणताः सन्ति। बहु क्षेत्रेषु इदानीमेव मया उक्तम्, अहम् उक्तवती, ಎಲ್ಲ ಕ್ಷೇತ್ರಗಳಲ್ಲಿ ಬಹುವಿಧ ಕ್ಷೇತ್ರಗಳಲ್ಲಿ ಇವರೆಲ್ಲ ಪಾಂಡಿತ್ಯವನ್ನು ಹೊಂದಿದರು. ತಥೈವ ಅನೇಕೇಷು ಕ್ಷೇತ್ರೇಷು ಪರಿಣತಾः सन्ति। तर्हि प्राचीनकवयः तु सन्ति इति वयं जानीमः। कालिदासः, वेदव्यासः इत्यादयः प्राचीनकवयः सन्ति इति आसन् इति वयं जानीमः। अद्यापि लेखकाः सन्ति वा, कवयः सन्ति वा इति प्रश्ने कृते अवश्यं सन्ति एव। संस्कृतरक्षणार्थं संस्कृतेः रक्षणार्थम् अपि अद्य कवयः बहवः सन्ति। तेषु वयं सर्वे जानीमः डॉक्टर आर् गणेश महोदयः, तथैव डॉक्टर जनार्दन हेगडे महोदयः, डॉक्टर विश्वास महोदयः इत्यादयः गण्याः श्रेष्ठाः अस्मिन् जगति अपि अद्यापि सन्ति। लेखकाः सन्ति, कवयः सन्ति इत्यादि। तेषु रङ्गनाथशर्मा महोदयः अग्रगण्यः अस्ति। वयं सर्वे जानीमः। अद्यतनपाठं पश्यामः। 13 पाठः
पण्डितः भास्करः इति शिरोनाम। तर्हि शिरोनामस्य अर्थः कः? पण्डितः ಅಂದರೆ ಏನು ಅರ್ಥ? ವಿದ್ವಾನ್, स्कालर् इति अर्थः। भास्करः अर्थः सूर्यः। तर्हि कः सम्बन्धः एतस्य नाम्नः सम्बन्धः कः इति पश्यामः चेत् वयं सर्वे जानीमः, सूर्यः यदा उदेति तदा सर्वाणि कार्याणि सफलानि भवन्ति, सर्वेपि उत्सुकाः भवन्ति। अंधकारं नाशयति सूर्यः, चैतन्यं ददाति। तथैव संस्कृतलोके श्रीरङ्गनाथशर्मा महोदयः संस्कृतलोके सूर्यः इव भूत्वा, श्रेष्ठः इव भूत्वा, अग्रगण्यः मेरुपर्वतः एषः कार्यं कृतवान्। एतेन सर्वाणि संस्कृतकार्याणि अपि सफलानि अभवत्, तथैव भवत् अस्ति इति वयं जानीमः। अद्यतनपाठं पश्यामः। सर्वे सिद्धाः सन्ति किल? छात्राः पुस्तकं स्वीकुर्वन्तु, लेखनसामग्रीः स्वीकुर्वन्तु। अहं प्रश्नान् पृच्छामि, उत्तरं दातव्यं, बहुमानम् अपि अस्ति। कर्नाटकेषु शिवमोग्गामण्डलम् इति मलेनाडुसीमायाः राजधानी इति प्रसिद्धम् अस्ति। कर्नाटकराज्ये शिवमोग्गा इति मण्डलम् अस्ति। मण्डलम् अर्थः डिस्ट्रिक्ट्, जिल्ले। मलेनाडुसीमायाः राजधानी इति प्रसिद्धं। राजधानी इति प्रसिद्धं। किं प्रसिद्धं? शिवमोग्गामण्डलं। किम् इति प्रसिद्धं? राजधानी इति प्रसिद्धं। सर्वे जानन्ति भवन्तः? उत्तरमपि ददातु। किं, कस्मिन् राज्ये? आन्ध्रराज्ये वा अथवा केरलराज्ये वा? न, कर्नाटकराज्ये शिवमोग्गा इति मण्डलं। मण्डलम् अर्थः डिस्ट्रिक्ट्, उपमण्डलम् अर्थः तालूक्। मण्डलं किं? मण्डलस्य नाम किं? शिवमोग्गा इति नाम। सो तत्र राजधानी इति प्रसिद्धं। किं राजधानी इति प्रसिद्धं? शिवमोग्गामण्डलं मलेनाडुसीमायाः राजधानी इति प्रसिद्धं। प्रसिद्धम् इत्युक्ते प्रख्यातं, फेमस् इति अर्थः। तत्र सोरबा नामके उपमण्डले नडहळ्ळि इति कश्चन ग्रामः अस्ति। तत्र इत्युक्ते तत्र शिवमोग्गा मण्डले सोरबा नामके उपमण्डले, मण्डलम् अर्थः डिस्ट्रिक्ट्, जिल्ला, उपमण्डलम् अर्थः तालूक्। सो उपमण्डलस्य नाम किं? सोरबा। तत्र कः ग्रामः अस्ति? नडहळ्ळि इति ग्रामः अस्ति। कः ग्रामः? नडहळ्ळि इति ग्रामः अस्ति। ग्रामस्य नाम किं? छात्राः वदन्तु। भवन्तः सर्वेपि उत्सुकाः सन्ति। ग्रामस्य नाम किं? नडहळ्ळि इति ग्रामः। कस्मिन् उपमण्डले? सोरबा नामके उपमण्डले। सो सोरबा नामक उपमण्डले कः ग्रामः अस्ति? नडहळ्ळि ग्रामः अस्ति। एषु वाक्येषु पश्यामः व्याकरण अंशाः के इति पश्यामः। एकवारम् उक्तवती, प्रसिद्धम् अर्थः प्रख्यातं। कर्नाटकेषु नपुंसकलिङ्गं, सप्तमी विभक्तिः बहुवचनं, सीमायाः स्त्रीलिङ्गं, षष्ठी विभक्तिः एकवचनम्। अव्ययपदानि कानि? तत्र, इति, तथैव उपमण्डलं नपुंसकलिङ्गं, सप्तमी विभक्तिः एकवचनं, ग्रामः पुल्लिङ्गं, प्रथमा विभक्तिः एकवचनं। भाषायाः सम्यक् ज्ञानार्थं व्याकरण अंशः अत्यन्त आवश्यकः अस्ति। अतः सम्यक् सर्वेपि व्याकरण अंशे अपि अवधानं ददतु छात्राः। अस्तु, तस्मिन् ग्रामे, कस्मिन् ग्रामे? नडहळ्ळि इति ग्रामे श्री तिम्मप्पवर्यः नाम कश्चन कृषकः आसीत्। कश्चन कृषकः, यारो ಒಬ್ಬರು ರೈತರು ಇದ್ರು। कस्मिन् ग्रामे? नडहळ्ळि इति ग्रामे। कृषकस्य नाम किं? तिम्मप्पवर्यः, श्री तिम्मप्पवर्यः। सो कश्चन कृषकः आसीत्। तस्य पत्नी श्रीमती जानकम्म। तयोः 4 पुत्राः, 3 पुत्र्यः सन्ति।
कस्य पत्नी श्रीमती जानकम्मा, तस्य पत्नी श्रीमती जानकम्मा। तयोः दम्पत्योः कति पुत्राः, आहत्य कति पुत्राः आसन्? 7 पुत्राः। तेषु पुत्राः कति? 4 पुत्राः, 3 पुत्र्यः। 4 ಗಂಡು ಮಕ್ಕಳು ಹಾಗೂ 3 ಹೆಣ್ಣು ಮಕ್ಕಳು ಇದ್ದರು. ತಸ್ಯ ಕತಿ आहत्य 7 पुत्राः। तेषु 7 पुत्रेषु 4th पुत्रः ಶ್ರೀರಂಗನಾಥಶರ್ಮಾ ಮಹಾಭಾಗಾಃ। तेषु ಅವರಲ್ಲಿ 4ನೆಯ ಮಗ ಕತಮಃ ಪುತ್ರಃ ವದಂತು? 4th पुत्रः ಶ್ರೀರಂಗನಾಥಶರ್ಮಾ ಮಹಾಭಾಗಾಃ। एते कस्मिन् वर्षे जन्म प्राप्तवन्तः? भारतीय पंचांगानुगुणं राक्षसनामके संवत्सरे वैशाखशुक्लपञ्चम्यां पुनर्वसु नक्षत्रे अजायत। कस्मिन् संवत्सरे? राक्षसनाम इति संवत्सरे वैशाखशुक्लपञ्चम्यां। कस्यां? वैशाखशुक्लपञ्चम्यां पुनर्वसु नक्षत्रे जन्म प्राप्तवन्तः। आङ्ग्लपञ्चाङ्गानुगुणं पश्यामः चेत् 1916 वर्षे एप्रिल् मासे 6 दिनाङ्के जन्म प्राप्तवान्। एते श्रीरङ्गनाथशर्मा महाभागाः 1916 वर्षे एप्रिल् मासे 6 दिनाङ्के जन्म प्राप्तवान्। अत्र व्याकरण अंशान् पश्यामः। एतदस्ति विशेषणविशेष्यं। वयं सर्वे जानीमः विशेष्यपदं यस्यां विभक्तौ, यस्मिन् लिङ्गे, यस्मिन् वचने भवति, तस्यां विभक्तौ, तस्मिन् वचने, तस्मिन् लिङ्गे भवति इति विशेषणपदं भवति इति जानीमः। अत्र केचन सन्ति। तस्मिन् ग्रामे, ग्रामे इति सप्तमी विभक्तौ अस्ति, पुल्लिङ्गम् अस्ति, एकवचने अस्ति। अतः तस्मिन् अपि सप्तमी विभक्तौ एकवचने एव अस्ति, पुल्लिङ्गे अस्ति। एतद् तस्मिन् इति सर्वनामविशेषणपदमस्ति। सर्वनामविशेषणं, संख्याविशेषणम् इत्यादयः विशेषणानि सन्ति। एतद् तस्मिन् इति पदं सर्वनामपदविशेषणं। तस्मिन् ग्रामे कश्चन ग्रामः। कीदृशः ग्रामः? कः ग्रामः? कश्चन ग्रामः, ಯಾವುದೋ ಒಂದು ಹಳ್ಳಿ। ग्रामः इति पुल्लिङ्गपदं कः प्लस् चन कश्चन विसर्गसन्धिः भवति तत्र। अतः कः कश्चन ग्रामः, कः प्लस् चन कश्चन ग्रामः। ग्रामः इति पुल्लिङ्गपदम् अस्ति, अतः कः अपि पुल्लिङ्गपदं प्रथमाविभक्तौ एकवचने अस्ति। तथैव अन्यदेकं वाक्यं पश्यामः। कश्चन कृषकः। कश्चन कृषकः। कृषकः इति कस्मिन् लिङ्गे अस्ति? वदन्तु सर्वेपि। कृषकः पुल्लिङ्गे अस्ति, अतः कश्चन इति भवति। काचन इति न भवति, कश्चन कृषकः। तयोः दम्पत्योः। दम्पत्योः द्विवचने अस्ति, षष्ठीविभक्तिः द्विवचने अस्ति, अतः तयोः अपि षष्ठीविभक्तिः द्विवचनं भवति। तथैव 4 पुत्राः सन्ति। कति पुत्राः? 4 पुत्राः। अत्र 4 इति पदं संख्याविशेषणं वदति। पदं संख्याविशेषणपदं वदति। पुत्राः इति पुल्लिङ्गे बहुवचने अस्ति, प्रथमाविभक्तौ अस्ति, अतः 4 पुत्राः इति वयं वदामः। 4 पुत्राः। 3 पुत्र्यः। पुत्र्यः ಹೆಣ್ಣುಮಕ್ಕಳು. कति पुत्र्यः? 3 पुत्र्यः सन्ति।
अतः एतानि पदानि विशेष्यपदानि सन्ति। वयं जानीमः विशेषणपदं विशेष्यपदम् अनुसरति। यस्मिन् लिङ्गे यस्मिन् वचने यस्यां विभक्तौ भवति तस्मिन् लिङ्गे तस्मिन् वचने तस्यां विभक्तौ विशेषणपदमपि भवति। एतद् व्याकरण अंशं वयं सर्वदा मनसि स्थापयामः। अग्रे पश्यामः, कृषिः, वेदान्तः, योगः, आयुर्वेदः इत्यादिषु परिणतः श्रीवेङ्कप्पवर्यः महाभागः एतस्य पितृव्यः। श्रीरङ्गनाथशर्ममहोदयस्य पितृव्यः अर्थः पितुः सहोदरः, चिक्कप्प। कस्य पितृव्यः? श्रीरङ्गनाथशर्ममहाभागस्य पितृव्यः श्रीवेङ्कप्पवर्यमहोदयः। सः पितृव्यः कस्मिन् क्षेत्रे सः परिणतः आसीत्? कृषिक्षेत्रे बहु पारङ्गतः आसीत्, वेदान्तक्षेत्रे अपि बहु परिणतः आसीत्, योगक्षेत्रे, आयुर्वेदक्षेत्रे इत्यादिषु क्षेत्रेषु परिणतः आसन्। एतस्य रङ्गनाथशर्ममहाभागस्य पितृव्यः। अग्रे पश्यन्तु, बहुषु क्षेत्रेषु एषः अग्रगण्यः आसीत्, परिणतः आसीत्। पितृव्येण प्रेरितस्य श्रीरङ्गनाथवर्यस्य प्राथमिकः अभ्यासः कुत्र अभवत्? पश्यामः। पितृव्येण प्रेरितः अभवत् एषः कः? रङ्गनाथवर्यः। श्रीरङ्गनाथवर्यः केन प्रेरितः? प्रेरणार्थं कोऽपि आवश्यकः खलु, पठनार्थं ಕಾರ್ಯಸಾಧನಾರ್ಥಂ ಕೋಪಿ ಅವಶ್ಯಕ. ಯಾರಾದರೂ ಒಬ್ಬರು ನಮಗೆ ಹಿಂದೆ ತಳ್ಳಬೇಕು ಓದಕ್ಕೆ, ಮಾಡೋಕ್ಕೆ, ಕೆಲಸ ಮಾಡೋಕ್ಕೆ. ಸೊ ಏವಂ ಶ್ರೀರಂಗನಾಥ ಮಹೋದಯಸ್ಯ ಅಪಿ ಪ್ರೇರಕः कः आसीत्? एषः पितृव्यः, तस्य पितृव्यः आसीत्. सो पितृव्येण प्रेरितः श्रीरङ्गनाथवर्यः प्राथमिक अभ्यासः, विद्याभ्यासः स्वग्रामे एव अभवत्. कुत्र अभवत्? एल्ले आयितु ಅವರ ಪ್ರಾಥಮಿಕ ಅಭ್ಯಾಸः? ಸ್ವಗ್ರಾಮೇ एव अभवत्. ತನ್ನ ಸ್ವಂತ ಊರಲ್ಲಿ ಆಯಿತು. अग्रे पश्यामः, बाल्ये एव श्रीरङ्गनाथशर्ममहाभागस्य कस्मिन् क्षेत्रे आसक्तिः आसीत् इति पश्यामः चेत्, बाल्ये एव, बाल्यकालदಲ್ಲಿಯೇ संस्कृत अध्ययने विशेष आसक्तिः आसीत्. ವಿಶೇಷ ಆಸಕ್ತಿ ಯಾವುದರಲ್ಲಿ ಇತ್ತು? ಸಂಸ್ಕೃತ ಪಠನೆ, ಸಂಸ್ಕೃತ ಓದೋದಲ್ಲಿ ಅವರ ಆಸಕ್ತಿ ಬಹು ಅಧಿಕ ಆಸೀತ್. एषः महाभागः अगडी ग्रामस्थे आनन्दवने. सो अगडी इति एकः ग्रामः अस्ति, तत्र कर्नाटके अस्ति. तस्मिन् ग्रामे आनन्दवने इति प्रदेशे केलदी ग्रामस्थे श्रीरामेश्वरक्षेत्रे च अध्ययनम् अकरोत्. कः अध्ययनम् अकरोत्? श्रीरङ्गनाथशर्ममहाभागः अध्ययनम् अकरोत्. कुत्र अध्ययनम् अकरोत्? ಎಲ್ಲೆಲ್ಲಿ ಅವರು ಅಭ್ಯಾಸ ಮಾಡಿದರು? अगडी ग्रामस्थे आनन्दवने. कस्मिन् ग्रामस्थे? अगडी इति ग्रामस्थे. प्रश्नान् पृच्छामि, बहुमानमपि स्वीकुर्वन्तु भवन्तः. केलदी इति ग्रामस्थे वयं सर्वे जानीमः, श्रीरामेश्वरक्षेत्रे अस्मिन् ग्रामे अध्ययनम् अकरोत्. अग्रे पश्यामः, व्याकरण अंशान् पश्यामः. वयं सर्वे क्रियापदानि जानीमः. अत्र बहूनि क्रियापदानि उपयुक्तानि, तेषां व्याकरण अंशः ज्ञातव्यः एव. संस्कृतभाषायां त्रिविधाः धातवः भवन्ति. एकम् आत्मनेपदी धातवः, परस्मैपदी धातवः, उभयपदी धातवः इति सन्ति. एवम् अजायत इति पदम् आत्मनेपदी क्रियापदम्. एतद् कस्मिन् लकारे अस्ति? लङ् लकारे अस्ति. भूतकालस्य अर्थं ददाति. ಯಾವ ಲಕಾರದಲ್ಲಿ ಭೂತಕಾಲದ ಅರ್ಥ ಕೊಡುತ್ತೆ? ಅಜಾಯತ, ಜನ್ಮ ಪ್ರಾಪ್ತವಾನ್, ಜನಿಸಿದರು.
प्रथमपुरुषः एकवचनं, तथैव अन्यदेकं क्रियापदम् अभवत् भूधातुः लङ्लकारः भूतकालः प्रथमपुरुषः एकवचनम्। आसीत् इति क्रियापदं भूतकालस्य क्रियापदं लङ्लकारः। संस्कृतभाषायां क्रियापदानि त्रिविधाः भवन्ति। एकं तु परस्मैपदी धातवः, आत्मनेपदी धातवः, तृतीयम् उभयपदी धातवः। अजायत इत्युक्ते जन्म प्राप्तवान्, एतद् क्रियापदम् आत्मनेपदौ भवति। कस्मिन् लकारे अस्ति? लङ्लकारे अस्ति, प्रथमपुरुषे अस्ति, एकवचने अस्ति। अभवत् इति परस्मैपदी क्रियापदं लङ्लकारः भूतकालार्थं ददाति, प्रथमपुरुषः एकवचनम्। आसीत् इति अस् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम्। अस्ति इति क्रियापदम् अस् धातुः लट्लकारः वर्तमानकालस्य अर्थं बोधयति, प्रथमपुरुषः एकवचनं। व्याकरण अंशः अत्यवश्यं पठनीयः, ज्ञातव्यः एव। इदानीं पश्यामः, महोदयस्य गुरुषु द्वौ प्रमुखौ स्तः, श्रीकेशवशास्त्री महोदयः तथैव श्रीनारायणशास्त्री महोदयः। सर्वेषां कृते अस्माकं कृते गुरवः आवश्यकाः एव। तथैव रङ्गनाथशर्मा महाभागस्य द्वौ प्रमुखौ गुरुस्तः, श्रीकेशवशास्त्री महोदयः श्रीनारायणशास्त्री महोदयः। कौ तौ वदन्तु? श्रीकेशवशास्त्री महोदयः तथा श्रीनारायणशास्त्री महोदयः। अग्रे पश्यामः, रङ्गनाथवर्य महोदयः अग्रिम अध्ययनार्थम्, उन्नत अध्ययनार्थं कुत्र गतवन्तः? कुत्र इति पश्यामः चेत्, काव्यसाहित्य अध्ययनानन्तरं, कस्य अध्ययनानन्तरं? काव्यस्य साहित्यस्य अध्ययनानन्तरं कुत्र आगतवन्तः? बेङ्गलूरुनगरे श्रीचामराजेन्द्र संस्कृतमहाविद्यालये उन्नत अध्ययनस्य आरम्भम् अकरोत्। कुत्र उन्नत अध्ययनस्य आरम्भम् अकरोत्? उन्नतव्यासङ्गಕ್ಕಾಗಿ ಬೆಂಗಳೂರಿನಲ್ಲಿರುವಂತಹ ಶ್ರೀಚಾಮರಾಜೇಂದ್ರ ಸಂಸ್ಕೃತ ಮಹಾವಿದ್ಯಾಲಯದಲ್ಲಿ ಪಠನम् ಅಕರೋತ್, तस्य आरम्भं अकरोत्। अध्ययनं तु बहु कष्टम् अस्ति, सर्वेषाम् अपि अस्ति। महता कष्टेन आत्मविश्वासेन च पठित्वा जीवन् भद्राणि पश्यति इति वचनस्य सार्थक्यम् अकरोत्। वयं सर्वे जानीमः, विद्यार्थी सुखम् इच्छति चेत् विद्या न भवति। अतः महता कष्टेन आत्मविश्वासेन च पठित्वा जीवन् भद्राणि पश्यति इति वचनस्य सार्थक्यम् अकरोत्। सर्वे जानीमः, शरीरम् एव खलु धर्मसाधनार्थं ज्येष्ठाः वदन्ति। यदि शरीरम् आरोग्ययुतम् अस्ति तर्हि कार्याणि सफलानि कर्तुं शक्नुमः। अतः एतस्य भावार्थः अस्ति, एवम् आरोग्ययुतं जीवनम् अस्ति चेत् वयं सफलानि कर्तुं शक्नुमः। अलङ्कार व्याकरण वेदान्तशास्त्रेषु विद्वत् पदवीं सम्पाद्य स्वाध्यायेन कन्नडपण्डितपरीक्षाम् अपि समुत्तीर्णः अभवत्। पश्यन्तु, संस्कृतक्षेत्रे संस्कृतभागे किं किं पदवीं प्राप्तवन्तः एते महाभागाः? अलङ्कारशास्त्रे, व्याकरणशास्त्रे, वेदान्तशास्त्रेषु विद्वत् पदवीं सम्पाद्य स्वाध्यायेन ಮತ್ತೆ ಕನ್ನಡದ ಪಂಡಿತ ಪರೀಕ್ಷಾಯಾಮ್ ಅಪಿ ಸಮುತ್ತೀರ್ಣಃ ಅಭವತ್. ನ ಕೇವಲಂ ಸಂಸ್ಕೃತಶಾಸ್ತ್ರೇಷು ಅಪಿತು ಕನ್ನಡ ಪಂಡಿತ ಪರೀಕ್ಷಾಯಾಮ್ ಅಪಿ ಸಮುತ್ತೀರ್ಣಃ ಭೂತ್ವಾ ಏತೆ ಅಗ್ರಗಣ್ಯಾಃ ಸಂತಿ. ಸಂಸ್ಕೃತಲೋಕೆ सूर्यः इव कार्यं कृतवान् अस्ति. अग्रिमं भागं वयम् अन्यस्मिन् दिने पश्यामः, अन्यस्मिन् पाठे पश्यामः. पुनर्मननस्य पश्यामः. इदानीं पुनर्मननम् इति किम् इति चेत्, लिङ्गविभक्तिवचनानि लिखत. लिङ्गं विभक्तिः वचनानि किम् इति पश्यामः.
विद्वान् इति पदं सकारान्तपुल्लिङ्गपदं विद्वान् इति पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं। कृषकः पुल्लिङ्गपदं प्रथमा विभक्तिः एकवचनं। विद्या स्त्रीलिङ्गपदं प्रथमा विभक्तिः किं वचनं वदन्तु सर्वे? एकवचनं। पत्नी इति किं लिङ्गं? स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं। वदन्तु भवन्तः सर्वेपि मया सह वदन्तु। श्रीमती इति किं पदं? स्त्रीलिङ्गपदं। का विभक्तिः? प्रथमा विभक्ति वा? सत्यं। किं वचनं? एकवचनं। तयोः किं पदं? किं लिङ्गं? पुल्लिङ्गं। षष्ठी विभक्तिः द्विवचनं। पुत्र्यः किं लिङ्गं? वदन्तु, पुल्लिङ्गं वा स्त्रीलिङ्गं वा? पुत्र्यः स्त्रीलिङ्गं। समीचीनं। प्रथमा विभक्तिः बहुवचनम्। अग्रे पश्यामः। सन्धिं विभज्य नाम लिखत। किं कः विद्याभ्यासः। सन्धिं विभज्य नाम लिखतु। वदन्तु भवन्तः। विद्याभ्यासं कथं वयं विभागं कुर्मः? विद्या प्लस् अभ्यासः, विद्याभ्यासः, सवर्णदीर्घसन्धिः। अन्यदेकं पश्यामः। एवाभवत्। एव प्लस् अभवत्, एवाभवत्। का सन्धिः? वदन्तु सर्वे। सवर्णदीर्घसन्धिः। अग्रिमं पश्यामः। अध्ययनस्यारम्भम्। अध्ययनस्य प्लस् आरम्भम्, अध्ययनस्यारम्भं, सवर्णदीर्घसन्धिः। अग्रिमं पश्यामः। किम् अस्ति? अत्रैकः। अत्र प्लस् एकः, अत्रैकः, वृद्धिसन्धिः। सर्वेषां शुभं भवतु। वदत संस्कृतं, जयतु भारतम्।